मम्मटाचार्यः संस्कृतक्षेत्रे महान् आलङ्कारिकः वर्तते। मम्मटाचार्यः महान् वैयाकरणः अपि आसीदिति ज्ञायते। यतः तस्य ग्रन्थे बहुत्र महाभाष्यस्य उल्लेखः कृतवान्। मम्मटाचार्यः काव्यप्रकाशः शब्दव्यापारविचारश्चेति ग्रन्थद्वयं लिखितवान्। काव्यप्रकाशकर्ता राजानकसंज्ञाब्राह्मणकुलोत्पन्नो मम्मटाचार्यः काश्मीरदेशे जनिं प्राप्तवान्। अयमेव गुणदोषरीत्यलङ्कारान् संक्षिप्य यथाशास्त्रं परिष्कृत्य च सोन्मीलिते काव्यप्रकाशे प्रथमं दर्शितवान्। अचिरात् प्रवृत्तान् ध्वनिविषयान् यथाक्रमं प्रतिपादितम्। अनेन विरचितस्य काव्यप्रकाशस्य टीकाः कर्तारश्च अग्रे प्रतिपाद्यते। संकेतः जैनमाणिक्यचन्द्राचार्यः, बालचित्तानुरञ्जिनी सरस्वतीतीर्थः, दीपिका जयन्तभट्टः, आदर्शः संकेतः सोमेश्वरभट्टः, दर्पणः विश्वनाथकविराजः, विस्तारिका परमानन्दचक्रवर्ती भट्टाचार्यः, निदर्शनं सारसमुञ्जयः राजानकानन्दकविः, सारबोधिनी श्रीवत्सलाञ्जनभट्टाचार्यः, आदर्शः महेश्वरभट्टाचार्यः, काव्यप्रकाशटीका कमलाकरभट्टः, नरसिंहमनीषा नरसिंहठाक्कुरः, सुधासागरः भीमसेनदीक्षितः, बालबोधिनी भट्टवामनाचार्यः। एवं श्रीधर चण्डीदास भास्करप्रभृतिभिर्विरचिता 50 काव्यप्रकाशस्य टीकाः वर्तन्ते।